अतः प्रकृते अर्थज्ञानफलकत्वं नोचितम् इति पुनः मध्यस्थदृष्ट्या पूर्वपक्षः तत्र एवं समाधानम् अङ्गीक्रियते। अर्थज्ञानं प्रकारा पुस्तकपाठादिना प्रकारान्तरेणापि सम्भवेत् परन्तु तद्वारा यत् अर्थज्ञानं जातं तादृश अर्थज्ञानम् अनुष्ठानोपयोगी न भवति इति कल्प्यते इति तत् कथं तत्र उदाहरणं दीयते। यथा तावत् व्रीहि न वहन्ति इति विधिः वर्तते। तत्र अवघातेन यत् फलं जन्यते तृषविमोकरूपफलं तत् अवघातव्यतिरिक्त नखविदननादिनापि जन्यते। अतः तत्र यत्र नखविदननादिना तृषविमोकः सम्पद्यते तत्र अवघातव्यर्थः इति चेत् तत्र किमुच्यते अवघातेनैव तृषविमोकं सम्पाद्य तादृशपरम्परया तण्डुलनिष्पत्तिद्वारा पुरोडाशादि द्रव्यं निर्माय तेन द्रव्येण यागे आहुतिः क्रियेत तदानीमेव तज्जन्यं तादृशयागजन्यम् अपूर्वं भवेत् नान्यथा इति नियमः कल्प्यते। तद्वदेव प्रकृतेपि अर्थज्ञानं प्रकारान्तरेण सम्भवेत् तथापि प्रकारान्तरेण जातस्य अर्थज्ञानस्य अत्र अनुष्ठाने उपयोगिता तथा न भवेत् अदृष्टजनकत्वं न भवेत्। वेदाध्ययनेनैव यत् अर्थज्ञानं जातं तादृश अर्थज्ञानद्वारा कृत्वनुष्ठानं भवेत् तदैव तत् कृत्वपूर्वं तादृशफलजनकं भवेत् तदैव तेन क्रतुना अपूर्वं जन्येत नान्यथा इति नियमः कल्प्यते। अतः प्रथमसोपाने दृष्टे सम्भवति अदृष्टकल्पनायाः अन्यायत्वात् इति न्यायेन दृष्टफलम् अवश्यं स्वीक्रियते। तदनन्तरं तद्दृष्टफलं प्रकारान्तरेणापि भवति इति चेत् तत्र नियमः कल्प्यते। अतः अन्ते तावत् एतादृशवेदाध्ययनजन्यार्थज्ञानद्वारा यत्र कृत्वनुष्ठानं भवति तत्रैव अपूर्वं भवेत् तत्रैव फलं भवेत् इति नियमः कल्प्यते इति। अत्र मध्ये काचित् आशङ्का भवति, अस्तु फलविषयः अन्यः, अपरः बाधः आगच्छति इति। कः बाधः इति? वेदमधीत्य स्नायात् इति स्मृतिः वर्तते। तत्र तावत् वेदाध्ययनानन्तरं समावर्तनं कर्तव्यमिति, स्नानं नाम अत्र समावर्तनं, स्नायात् समावर्तनं कुर्यादिति। अत्र तदानन्तरीय अध्ययनानन्तरीयं समावर्तनक्रियायाः तत्र बोधनं भवति। तदा चेत् तादृश आनन्तर्यं बाध्येत, वेदाध्ययनं कृत्वा अनन्तरं मीमांसाशास्त्राध्ययनं कृत्वा अनन्तरं तादृश समावर्तनं क्रियते चेत् अनुष्ठानात् प्राक् यागानुष्ठानात् प्राक् गृहस्थो भवेत्, तदर्थं समावर्तनं कृत्वा करणीयं। परन्तु यदि वेदाध्ययनं कृत्वा अनन्तरं एतादृशमीमांसाशास्त्रविचारमपि कृत्वा अनन्तरं समावर्तनं क्रियते तर्हि वेदाध्ययनसमावर्तनयोः नैरन्तर्यं यत् प्रतिपादितं तद् बाध्यते इति। तत्र एवं समाधानम् उक्तं, तत्र तावत् एककर्तृकत्वमेव पौर्वापर्यम् उक्तं, परन्तु नैरन्तर्यं नोच्यते। अतः अत्र त्वाप्रत्ययेन एककर्तृकत्वमात्र विवक्षितं, तत् वेदाध्ययनं पूर्वं क्रियते, तदनन्तरं मीमांसाशास्त्रविचारोऽपि क्रियते, तदनन्तरं विवाहः, तदनन्तरं समावर्तनं क्रियते, तदनन्तरं वा तदनन्तरं यागाद्यनुष्ठानं भवेत्, तदापि सम्भवति। अतः स्मृतिबाधो नास्ति। अतः अर्थज्ञानपर्यन्तं वेदाध्ययनस्य फलवत्त्वम् अङ्गीकर्तव्यम् इति भाष्यसिद्धान्तः।